श्री प्रदोष पूजा महिम वर्णनम ब्रह्मा शिवार्चन विधिम विधिभिर विदित्वा भक्त्या प्रदोष समये शिव पूजनेन पूज्यो भवत्यनुदिनं प्रणवान्ति तानि पञ्चाक्षराणि शिवनाम मनोहराणि वाणी च वाग्भिरमिता भीरभंगुरार्थे प्रस्तौति शंकर पदाम्बुज पूजनं च कृत्वा प्रदोष समये स्वमरांगनाभिः साकं प्रनृत्यति विभूति पवित्र गात्रा देवास्तावदुमा सहाय चरणाम्भोजं प्रदोषे मुहुर् बिल्वाद्यः कुसुमेश्च चंदनवरः संपूज्य जातोत्सवाः तत्पूजा विरतः कदापि न भवन्ति वामृता स्वादने को वाश्याद्विरतः प्रमोद विरतः को वा जगनमंडले कह प्राणी गणनाथ नाथ चरणाम्भोजार्चनानादरः सायंकालमवाप्य दुर्लभतरं ब्राह्मण्यमासाद्य च त्यक्त्वा केवलमन्त्यजानपि महापापाश्रयान् दुर्मुखान् दुर्वीर्यान् दुरदृष्टकोटिघटितान् जारोपजारोद्भवान् मन्येमुं पुरुषाधमं नरखरं दुर्वीर्यपातोद्भवम् पापिष्ठाति वरिष्ठमयपकुलस्त्रीयोनिगन्धोन्मुखम् यः सायं शिवलिङ्गसङ्गरहितः कार्यान्तरव्यापृतः शङ्गाराधनसाधनादिविमुखो भूभाररूपः परम् तद्वंशः प्रलयं प्रयाति सहसा तन्नाशकैस्तैर्विना ब्रह्माण्ड प्रलयः प्रदोष समये यः शङ्करानर्चकः तच्चित्तं खलु पित्तपीतमनिशं तातोऽपि तस्याधमः तन्माता व्यभिचारिणी सुनकजा जातापि सारासभे ब्रह्माण्डानि पुनाति शङ्कर परः सायं शिवाराधकः तत्तातः सुकृते सती च जननी तत्सोदरो ब्राह्मणः तत्सन्तान समृद्धिरप्यनुदिनं तस्याभिवृद्धिः सदा सन्तोषैर्धनधान्यदा रविभवा द्यभ्युच्चयः सन्ततं तत्पादाब्जरजः परं शिरसि मे तस्मै नमः सर्वदा यः सायं शिवलिङ्गपूजनतः श्रान्तः प्रणामैर्मुहुः नृत्योत्साहकरः कराद्यभिनयः अत्यादरादादर व्याहरेर्हर शङ्कर स्मर हर त्राहित्यमन्दोत्सव सङ्गस्तेन ममास्तु सन्ततमुमाकान्तं प्रदोषेषु यः क्षीराद्यैरभिषिच्य लिङ्गविलयं श्रीचन्दनालेपनेः बिल्वेरप्यमलेरमन्दविलसद्गन्धैर्मरन्दान्वितेः कुन्देरर्चयति प्रकृष्टविभवेः कर्पूरदीपादिभिः सत्सङ्गे दिनयापनं भवतु मे यः सायमीशार्चनम् ध्यात्वानन्दघनो विभूतिकवचो रुद्राक्षभूषोत्सवः जिह्वा शङ्करनामरूपसुसुधा पुरादरास्वादनं व्यासक्ता शिवलिङ्गपूजनमहोत् साहस्य सायं मुहुः वासः शान्मम तस्य मन्दिरवरे यः सायमीशार्चना नन्दापारतरङ्गसङ्गततनुर्भूतिप्रभाभूषितः
रुद्राक्षाभरणः प्रतिषणमपि श्रीमन्विरूपाक्षमाम् रक्ष्यं प्रेक्ष्य परीक्ष्य मामकधियां रक्षेति यः संवसेत् पाताले प्युरगेश्वर प्रभृतयः श्रीहाटकेशार्चनम् सायं शन्ततमेव शान्तहृदयाः सायं वधो संयुताः धूपैर्दीपगणैश्च चन्दनवरैः पुष्पैरमन्देरपि प्राज्याज्यान्नवरैरपारमधुरैर्नाट्यादिभिश्चान्वहम् सायङ्कालशिवार्चनस्य महिमा केनापि न ज्ञायते तस्मादेव विमोहमेत्य बहवः त्यक्त्वा शिवाराधनम् कुम्भीपाकमुपेत्य गर्भजनितं क्लेशं च सम्प्राप्यते संसारार्णवमञ्जनैरनुदिनं तिष्ठन्ति बम्बारवेः लोकेशाङ्करसङ्गतिः खलु सदा सायं शिवाराधनं ध्यानाय प्रभवत्यवश्यमसकृत तत्सङ्गतेस्तत्फलं सायस्यास्ति स एव भाग्यनिवः धारः सुराराधितः तत्पादाम्बुजपूजनेन भगवान् बालेक्षणस्तुष्यति आकल्पं यदि धर्मकोटिभिरहोरात्रं च यो नीयतां किं तेः सायमुमा सहाय चरणाम्भोजार्चनं चेद्भवेत् पाते व्रत्यसमं खलु व्रतमिदं त्यागेष्य किं दुर्भगो नश्यादेव ततः कदापि न परित्याज्यं शिवाराधनम् सायङ्कालशिवार्चनेन भगवान् तुष्टो यथा शङ्करः तदवन्नान्यविशेषकारनियमा चारैः सतुष्यत्यपि तस्मात् सायमुमा सहाय भजनं कृत्वा विमुक्तो भवेत् पापापारमहाम्बुराशिभिरपि प्राप्नोति भाग्यान्यपि ब्रह्मा शिवार्चनविधिं विधिभिर्विदित्वा भक्त्या प्रदोषसमये शिवपूजनेन पूज्यो भवत्यनुदिनं प्रणवान्ति तानि पञ्चाक्षराणि शिवनाम मनोहराणि वाणी च वाग्भिरमिताभिरभङ्गुरार्थे प्रस्तौति शङ्करपदाम्बुजपूजनं च कृत्वा प्रदोषसमये स्वमराङ्गनाभिः साकं प्रनृत्यति विभूतिपवित्रगात्रा देवास्तावदुमा सहाय चरणाम्भोजं प्रदोषे मुहुर् बिल्वाद्यः कुसुमैश्च चन्दनवरैः सम्पूज्य जातोत्सवाः तत्पूजाविरतः कदापि न भवन्ति वामृता स्वादने को वा स्याद्विरतः प्रमोदविरतः को वा जगन्मण्डले कः प्राणी गणनाथनाथ चरणाम्भोजार्चनानादरः सायङ्कालमवाप्य दुर्लभतरं ब्राह्मण्यमासाद्य च त्यक्त्वा केवलमन्त्यजानपि महापापाश्रयान् दुर्मुखान् दुर्वीर्यान् दुरदृष्टकोटिघटितान् जारोपजारोद्भवान् मन्येमुं पुरुषाधमं नरखरं दुर्वीर्यपातोद्भवम् पापिष्ठातिवरिष्ठमयपकुलस्त्रीयोनिगन्धोन्मुखम् यः सायं शिवलिङ्गसङ्गरहितः कार्यान्तरव्यापृतः शङ्गाराधनसाधनादिविमुखो भूभाररूपः परं तदवंशः प्रलयं प्रयाति सहसा
तन्नाशकैस्तैर्विना ब्रह्मांड प्रलयः प्रदोष समये यः शंकरा नरचकः तच्चित्तं खलु पित्तपीतमनिशं तातोपि तस्याधमः तन्माता व्यभिचारिणी सुनकजा जातापि सारा सभे ब्रह्मांडानि पुनाति शंकर परः सायं शिवाराधकः तत्तातः सुकृते सती च जननी तत्सोदरो ब्राह्मणः तत्संतान समृद्धिरप्यनुदिनं तस्याभिवृद्धि सदा संतोषैर्धनधान्यदा रविभवा द्यभ्युच्चयः संततं तत्पादाब्जरजः परं शिरसि मे तस्मै नमः सर्वदा यः सायं शिवलिंग पूजनतः श्रांतः प्रणामैर्मुहुः नृत्योत्साह करह कराद्यभिनयः अत्यादरादादर व्याहरेर्हर शंकर स्मर हर त्राहित्यमंदोत्सव संगस्तेन ममास्तु संततमुमाकांतं प्रदोषेषु यः शीराद्येरभिषिच्यलिंग विलयं श्रीचंदनालेपने बिल्वेरप्यमलेरमंद विलसद्गंधेर्मनंदान्विते कुंदेरर्चयति प्रकृष्ट विभवे कर्पूरदीपादिभिः सत्संगे दिनयापनं भवतु मे यः सायमीशार्चनम् ध्यात्वानन्दघनो विभूतिकवचो रुद्राक्षभूषोत्सवः जिह्वा शङ्करनामरूपसुसुधा पूरादरास्वादनं व्यासक्ता शिवलिङ्गपूजनमहोत् साहस्य सायं मुहुः वासः श्यान्मम तस्य मन्दिरवरे यः सायमीशार्चना नन्दापारतरङ्गसङ्गततनुर्भूतिप्रभाभूषितः रुद्राक्षाभरणः प्रतिक्षणमपि श्रीमन्विरूपाक्ष माम् रक्ष्यं प्रेक्ष्य परीक्ष्य मामकधिया रक्षेति यः संवसेत् पाताले प्युरगेश्वर प्रभृतयः श्रीहाटके शार्चनं सायं शन्ततमेव शान्तहृदया सायं वधू संयुताः धूपैर्दीपगणैश्च चन्दनवरेः पुष्पैरमन्देरपि प्राज्याज्यान्नवरैरपारमधुरैर्नाट्यादिभिश्चान्वः सायङ्कालशिवार्चनस्य महिमा केनापि न ज्ञायते तस्मादेव विमोहमेत्यबहवः त्यक्त्वा शिवाराधनम् कुम्भीपाकमुपेत्य गर्भजनितं क्लेशं च सम्प्राप्यते संसारार्णवमञ्जनेरनुदिनं तिष्ठन्ति बम्बारवे लोके शाङ्करसङ्गतिः खलु सदा सायं शिवाराधन ध्यानाय प्रभवत्यवश्यमसकृत तत्सङ्गतेस्तत्फलं सायस्यास्ति स एव भाग्यनिवः धारः सुराराधितः तत्पादाम्बुजपूजनेन भगवान् बालेक्षणस्तुष्यति आकल्पं यदि धर्मकोटिभिरहोरात्रं च यो नीयताम् किं तेः सायमुमा सहाय चरणां भोजार्चनं चेद्भवेत् पातिव्रत्यसमं खलु व्रतमिदं त्यागेष्य किं दुर्भगो नश्यादेव ततः कदापि न परित्याज्यं शिवाराधनं सायंकालशिवार्चनेन भगवान्
तुष्टो यथा शंकरः तदवन्नान्य विशेष कारणीयमां चारह सतुष्यत्यपि तस्मात् सायमुमा सहाय भजनं कृत्वा विमुक्तो भवेत् पापापारमहाम्बुरा शिभिरपि प्राप्नोति भाग्यान्यपि ब्रह्मा शिवार्चन विधिं विधिभिर्विदित्वा भक्त्या प्रदोष समये शिव पूजनेन पूज्यो भवत्यनुदिनं प्रणवान्ति तानि पञ्चाक्षराणि शिवनाम मनोहराणि वाणी च वाग्भिरमिता भीरभंगुरार्थे प्रस्तौति शंकर पदाम्बुज पूजनं च कृत्वा प्रदोष समये स्वमरांगनाभिः साकं प्रनृत्यति विभूति पवित्र गात्रा देवास्तावदुमा सहाय चरणाम्भोजं प्रदोषे मुहुर् बिल्वाद्यः कुसुमेश्च चन्दनवरः संपूज्य जातोत्सवाः तत्पूजा विरतः कदापि न भवन्ति वामृता स्वादने को वा स्याद्विरतः प्रमोद विरतः को वा जगन्मण्डले कः प्राणी गणनाथनाथ चरणाम्भोजार्चनादरः सायंकालमवाप्य दुर्लभतरं ब्राह्मण्यमासाद्य च त्यक्त्वा केवलमन्त्यजानपि महापापाश्रयान् दुर्मुखान् दुर्वीर्यान् दुरदृष्टकोटिघटितान् जारोपजारोद्भवान् मन्ये मुं पुरुषाधमं नरखरं दुर्वीर्यपातोद्भवम् पापिष्ठाति वरिष्ठमयपकुलस्त्रीयोनिगन्धोन्मुखम् यः सायं शिवलिङ्गसङ्गरहितः कार्यान्तरव्यापृतः शृङ्गाराधनसाधनादिविमुखो भूभाररूपः परम् तदवंशः प्रलयं प्रयाति सहसा तन्नाशकैस्तैर्विना ब्रह्माण्डप्रलयः प्रदोषसमये यः शङ्करानर्चकः तच्चित्तं खलु पित्तपीतमनिशं तातोऽपि तस्याधमः तन्माता व्यभिचारिणी सुनकजा जातापि सारासभे ब्रह्माण्डानि पुनाति शङ्करपरः सायं शिवाराधकः तत्तातः सुकृते सती च जननी तत्सोदरो ब्राह्मणः तत्सन्तान समृद्धिरप्यनुदिनं तस्याभिवृद्धिः सदा सन्तोषैर्धनधान्यदा रविभवा द्यभ्युच्चयः सन्ततं तत्पादाब्जरजः परं शिरसि मे तस्मै नमः सर्वदा यः सायं शिवलिङ्गपूजनतः श्रान्तः प्रणामैर्मुहुः नृत्योत्साहकरः कराद्यभिनयः अत्यादरादादर व्याहरेर्हर शङ्कर स्मर हर त्राहित्यमन्दोत्सव सङ्गस्तेन ममास्तु सन्ततमुमाकान्तं प्रदोषेषु यः क्षीराद्यैरभिषिच्य लिङ्गविलयं श्रीचन्दनालेपनेः बिल्वेरप्यमलैरमन्दविलसद्गन्धैर्मरन्दान्वितेः कुन्देरर्चयति प्रकृष्टविभवेः कर्पूरदीपादिभिः सत्सङ्गे दिनयापनं भवतु मे यः सायमीशार्चनम् ध्यात्वानन्दघनो विभूतिकवचो रुद्राक्षभूषोत्सवः जिह्वा शङ्करनामरूपसुसुधा पुरादरास्वादनं व्यासक्ता शिवलिङ्गपूजनमहो
साहस्य सायं मुहुः वासः शान्ममतस्य मन्दिरवरे यः सायमीशार्चना नन्दापारतरङ्गसङ्गततनुर्भूतिप्रभाभूषितः रुद्राक्षाभरणः प्रतिक्षणमपि श्रीमन्विरूपाक्ष माम् रक्ष्यं प्रेक्ष्य परीक्ष्य मामकधिया रक्षेति यः संवसेत् पाताले प्युरगेश्वर प्रभृतयः श्रीहाटकेशार्चनम् सायं शन्ततमेव शान्तहृदया सायं वधूः संयुताः धूपैर्दीपगणैश्च चन्दनवरैः पुष्पैरमन्देरपि प्राज्याज्यान्नवरैरपारमधुरैर्नाट्यादिभिश्चान्वहम् सायङ्कालशिवार्चनस्य महिमा केनापि न ज्ञायते तस्मादेव विमोहमेत्य बहवः त्यक्त्वा शिवाराधनम् कुम्भीपाकमुपेत्य गर्भजनितं क्लेशं च सम्प्राप्यते संसारार्णवमञ्जनैरनुदिनं तिष्ठन्ति बम्बारवेः लोकेशाङ्करसङ्गतिः खलु सदा सायं शिवाराधनं ध्यानाय प्रभवत्यवश्यमसकृत तत्सङ्गतेस्तत्फलं सायस्यास्ति स एव भाग्यनिवः धारः सुराराधितः तत्पादाम्बुजपूजनेन भगवान् बालेक्षणस्तुष्यति आकल्पं यदि धर्मकोटिभिरहोरात्रं च यो नीयतां किं तेः सायमुमा सहाय चरणाम्भोजार्चनं चेद्भवेत् पाते व्रत्यसमं खलु व्रतमिदं त्यागेष्य किं दुर्भगो नश्यादेव ततः कदापि न परित्याज्यं शिवाराधनम् सायङ्कालशिवार्चनेन भगवान् तुष्टो यथा शङ्करः तदवन्नान्यविशेषकारनियमा चारः सतुष्यत्यपि तस्मात् सायमुमा सहाय भजनं कृत्वा विमुक्तो भवेत् पापापारमहाम्बुराशिभिरपि प्राप्नोति भाग्यान्यपि ब्रह्मा शिवार्चनविधिं विधिभिर्विदित्वा भक्त्या प्रदोषसमये शिवपूजनेन पूज्यो भवत्यनुदिनं प्रणवान्ति तानि पञ्चाक्षराणि शिवनाम मनोहराणि वाणी च वाग्भिरमिताभिरभङ्गुरार्थे प्रस्तौति शङ्करपदाम्बुजपूजनं च कृत्वा प्रदोषसमये स्वमराङ्गनाभिः साकं प्रनृत्यति विभूतिपवित्रगात्रा देवास्तावदुमा सहाय चरणाम्भोजं प्रदोषे मुहुर् बिल्वाद्यः कुसुमैश्च चन्दनवरैः सम्पूज्य जातोत्सवाः तत्पूजाविरतः कदापि न भवन्ति वामृतास्वादने को वा स्याद्विरतः प्रमोदविरतः को वा जगन्मण्डले कः प्राणी गणनाथनाथ चरणाम्भोजार्चनानादरः सायङ्कालमवाप्य दुर्लभतरं ब्राह्मण्यमासाद्य च त्यक्त्वा केवलमन्त्यजानपि महापापाश्रयान् दुर्मुखान् दुर्वीर्यान् दुरदृष्टकोटिघटितान् जारोपजारोद्भवान् मन्येमुं पुरुषाधमं नरखरं दुर्वीर्यपातोद्भवम् पापिष्ठातिवरिष्ठमयपकुलस्त्रीयोनिगन्धोन्मुखम्
यह सायं शिवलिंग संगरहितः कार्यांतर व्यापृतः संगाराधन साधनादि विमुखो भूभार रूपः परम् तदवंशः प्रलयं प्रयाति सहसा तन्नाशकैस्तैर्विना ब्रह्मांड प्रलयः प्रदोष समये यः शंकरानर्चकः तच्चित्तं खलु पित्तपीतमनिशं तातोऽपि तस्याधमः तन्माता व्यभिचारिणी सुनकजा जातापि सारा सभे ब्रह्मांडानि पुनाति शंकर परः सायं शिवाराधकः तत्तातः सुकृते सती च जननी तत्सोदरो ब्राह्मणः तत्संतान समृद्धिरप्यनुदिनं तस्याभिवृद्धिः सदा संतोषैर्धनधान्यदा रविभवा द्यभ्युच्चयः संततम् तत्पादाब्जरजः परं शिरसि मे तस्मै नमः सर्वदा यः सायं शिवलिङ्गपूजनतः श्रान्तः प्रणामैर्मुहुः नृत्योत्साहकरः कराद्यभिनयः अत्यादरादादर व्याहरेर्हर शंकर स्मर हर प्राहित्यमन्दोत्सव संगस्तेन ममास्तु सन्ततमुमाकान्तं प्रदोषेषु यः क्षीराद्यैरभिषिच्यलिङ्गविलयं श्रीचन्दनालेपने बिल्वैरप्यमलैरमन्दविलसद्गन्धैर्मनन्दान्विते कुन्देरर्चयति प्रकृष्टविभवैः कर्पूरदीपादिभिः सत्सङ्गे दिनयापनं भवतु मे यः सायमीशार्चनम् ध्यात्वानन्दघनो विभूतिकवचो रुद्राक्षभूषोत्सवः जिह्वा शङ्करनामरूपसुसुधा पुरादरास्वादनं व्यासक्ता शिवलिङ्गपूजनमहोत् साहस्य सायं मुहुः वासः श्यान्मम तस्य मन्दिरवरे यः सायमीशार्चना नन्दापारतरङ्गसङ्गततनुर्भूतिप्रभाभूषितः रुद्राक्षाभरणः प्रतिक्षणमपि श्रीमन्विरूपाक्षमां रक्ष्यं प्रेक्ष्य परीक्ष्य मामकधियां रक्षेति यः संवसेत् पाताले प्युरगेश्वर प्रभृतयः श्रीहाटके शार्चनं सायं शन्ततमेव शान्तहृदया सायं वधू संयुताः धूपैर्दीपगणैश्च चन्दनवरेः पुष्पैरमन्देरपि प्राज्याज्यान्नवरैरपारमधुरेर् नाट्यादिभिश्चान्वहम् सायङ्कालशिवार्चनस्य महिमा केनापि न ज्ञायते तस्मादेव विमोहमित्यबहवः त्यक्त्वा शिवाराधनम् कुम्भीपाकमुपेत्य गर्भजनितं क्लेशं च सम्प्राप्यते संसारार्णवमञ्जनेरनुदिनं तिष्ठन्ति बम्बारवे लोके शाङ्करसङ्गतिः खलु सदा सायं शिवाराधन ध्यानाय प्रभवत्यवश्यमसकृत तत्सङ्गतेस्तत्फलं सायस्यास्ति स एव भाग्यनिवः धारः सुराराधितः तत्पादाम्बुजपूजनेन भगवान् बालेक्षणस्तुष्यति आकल्पं यदि धर्मकोटिभिरहोरात्रं च यो नीयतां किं तेः सायमुमा सहाय चरणां भोजार्चनं चेद्भवेत्
पाते व्रत्य समं खलु व्रतमिदं त्यागेश्य किं दुर्भगो नश्यादेव ततः कदापि न परित्याज्यं शिवाराधनं। सायंकाल शिवार्चनेन भगवान् तुष्टो यथा शंकरः तदवन्नान्य विशेषकारनियमा चारह सतुष्यत्यपि तस्मात् सायमुमा सहाय भजनं कृत्वा विमुक्तो भवेत्। पापापार महाम्बुरा शिभिरपि प्राप्नोति भाग्यान्यपि। ब्रह्मा शिवार्चन विधिं विधिभिर्विदित्वा भक्त्या प्रदोष समये शिव पूजनेन पूज्यो भवत्यनुदिनं प्रणवान्ति तानि पञ्चाक्षराणि शिवनाम मनोहराणि। वाणी च वाग्भिरमिता भीरभंगुरार्थे प्रस्तौति शंकर पदाम्बुज पूजनं च कृत्वा प्रदोष समये स्वमरांगनाभिः साकं प्रनृत्यति विभूति पवित्र गात्रा। देवास्तावदुमा सहाय चरणाम्भोजं प्रदोषे मुहुर् बिल्वाद्यः कुसुमेश्च चन्दनवरः संपूज्य जातोत्सवाः तत्पूजा विरतः कदापि न भवन्ति वामृता स्वादने। को वा स्याद्विरतः प्रमोद विरतः को वा जगन्मण्डले कः प्राणी गणनाथनाथ चरणाम्भोजार्चनादरः। सायंकालमवाप्य दुर्लभतरं ब्राह्मण्यमासाद्य च त्यक्त्वा केवलमन्त्यजानपि महापापाश्रयान् दुर्मुखान् दुर्वीर्यान् दुरदृष्टकोटिघटितान् जारोपजारोद्भवान्। मन्ये मुं पुरुषाधमं नरखरं दुर्वीर्यपातोद्भवम् पापिष्ठाति वरिष्ठमयपकुलस्त्रीयोनिगन्धोन्मुखम्। यः सायं शिवलिङ्गसङ्गरहितः कार्यान्तरव्यापृतः शृङ्गाराधनसाधनादिविमुखो भूभाररूपः परम्। तदवंशः प्रलयं प्रयाति सहसा तन्नाशकैस्तैर्विना ब्रह्माण्ड प्रलयः प्रदोष समये यः शङ्करानरचकः। तच्चित्तं खलु पित्तपीतमनिशं तातोऽपि तस्याधमः। तन्माता व्यभिचारिणी सुनकजा जातापि सारासभे। ब्रह्माण्डानि पुनाति शङ्कर परः सायं शिवाराधकः। तत्तातः सुकृते सती च जननी तत्सोदरो ब्राह्मणः। तत्सन्तान समृद्धिरप्यनुदिनं तस्याभिवृद्धिः सदा सन्तोषैर्धनधान्यदा रविभवा द्यभ्युच्चयः सन्ततम्। तत्पादाब्जरजः परं शिरसि मे तस्मै नमः सर्वदा। यः सायं शिवलिङ्गपूजनतः श्रान्तः प्रणामैर्मुहुः नृत्योत्साहकरः कराद्यभिनयः अत्यादरादादर व्याहरेर्हर शङ्कर स्मर हर त्राहित्यमन्दोत्सव। सङ्गस्तेन ममास्तु सन्ततमुमाकान्तं प्रदोषेषु यः क्षीराद्यैरभिषिच्य लिङ्गविलयं श्रीचन्दनालेपनेः बिल्वेरप्यमलेरमन्दविलसद्गन्धैर्मरन्दान्वितेः कुन्देरर्चयति प्रकृष्टविभवेः कर्पूरदीपादिभिः। सत्सङ्गे दिनयापनं भवतु मे यः सायमीशार्चनम्।
ध्यात्वानन्दघनो विभूतिकवचो रुद्राक्षभूषोत्सवः जिह्वाशङ्करनामरूपसुसुधा पुरादरास्वादनं व्यासक्ता शिवलिङ्गपूजनमहोत् साहस्य सायं मुहुः वासः शान्ममतस्य मन्दिरवरे यः सायमीशार्चना नन्दापारतरङ्गसङ्गततनुर्भूतिप्रभाभूषितः रुद्राक्षाभरणः प्रतिक्षणमपि श्रीमन्विरूपाक्ष मां रक्ष्यं प्रेक्ष्य परीक्ष्य मामकधिया रक्षेति यः संवसेत् पाताले प्युरगेश्वर प्रभृतयः श्रीहाटकेशार्चनं सायं शन्ततमेव शान्तहृदया सायं वधूः संयुताः धूपैर्दीपगणैश्च चन्दनवरैः पुष्पैरमन्देरपि प्राज्याज्यान्नवरैरपारमधुरैर्नाट्यादिभिश्चान्वहम् सायङ्कालशिवार्चनस्य महिमा केनापि न ज्ञायते तस्मादेव विमोहमेत्य बहवः त्यक्त्वा शिवाराधनम् कुम्भीपाकमुपेत्य गर्भजनितं क्लेशं च सम्प्राप्यते संसारार्णवमञ्जनैरनुदिनं तिष्ठन्ति बम्बारवेः लोकेशाङ्करसङ्गतिः खलु सदा सायं शिवाराधनं ध्यानाय प्रभवत्यवश्यमसकृत तत्सङ्गतेस्तत्फलं सायस्यास्ति स एव भाग्यनिवहा धारः सुराराधितः तत्पादाम्बुजपूजनेन भगवान् बालेक्षणस्तुष्यति आकल्पं यदि धर्मकोटिभिरहोरात्रं च यो नीयतां किं तेः सायमुमा सहाय चरणाम्भोजार्चनं चेद्भवेत् पातिव्रत्यसमं खलु व्रतमिदं त्यागेष्य किं दुर्भगो नश्यादेव ततः कदापि न परित्याज्यं शिवाराधनं सायङ्कालशिवार्चनेन भगवान् तुष्टो यथा शङ्करः तदवन्नान्यविशेषकारनियमा चारैः सतुष्यत्यपि तस्मात् सायमुमा सहाय भजनं कृत्वा विमुक्तो भवेत् पापापारमहाम्बुराशिभिरपि प्राप्नोति भाग्यान्यपि।